विंशः सर्गः सतां परिवृतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः मां दृष्ट्वा नागनासूरो गूहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह किञ्चिन्मनुष्या वा राक्षसाः कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितं स्वधर्मो रक्षसां भीरो सर्वथैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतदकामान् तु न त्वां स्प्रक्ष्यामि मैथिली कामं कामः शरीरे मे यथा कामं प्रवर्ततां देवि नेह भयङ्कार्यं मयि विश्वसि हि प्रिये प्रणयस्व च तत्त्वेन मैवं भूशोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपायिकानि ते विचित्राणि च माल्यानि छन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च गीतं नृत्तं च वाद्यं च लभमां प्राप्य मैथिली स्त्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणं मां प्राप्य हि कथं नु स्यास्त्वमनर्हासु विग्रहे इदं ते चारु सञ्जातं यौवनं व्यतिवर्तते यदतीतं पुनर्नैति श्रोतः शीघ्रमपामिव त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमात्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेहि रूपयौवनशालिनी कः पुमानति वर्तेत साक्षादपि पितामहः यद्यत्पश्यामि ते गात्रं शीतांशुसदृशानने तस्मिंस्तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते भवमैथिलिभार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणामाहृतानामितस्ततः सर्वासामेव भद्रन्ते ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीर्यमप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृदितध्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छमां क्रियतामद्य प्रतिकर्म तवोत्तम
उत्तमं सप्रभाण्यवसज्यन्तां तवांगे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष्व भोगान् यथा कामं पिबभीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वाधनानि च ललस्वमयि विस्रब्धा धृष्टमाज्ञापयस्व च मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव ऋद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चिरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः व्रतीस्थण्डिलशायी च शङ्के जीवति वा न वा न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरो बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात्त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुः कीर्तिमिन्द्रहस्तगतामिव चारुस्मिते चारुदति चारुनेत्रे विलासिनी मनोहरसि मे भीरो सुपर्णः पन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वासामैश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणी शुभ्रु रत्नानि च धनानि च तानि लोकांश्च सुश्रोणी मां च भुङ्क्ष्व यथा सुखं न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे विंशः सर्गः।